मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमदनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसलेयः खरध्वंसी विराधवध पण्डितः विभीषण परित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादत्पदळनः ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् धूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः।